त्रियायुधम् त्रिजन्म पाप संहारम् एकबिल्वम् शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस्चित्रैः कोमलैषु वै शिव पूजां करिष्यामि एकबिल्वं शिवार्पणम् अखंड बिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्व पापेभ्यः शिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिधं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस्चित्रैः कोमलैषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखंड बिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्व पापेभ्यः एकबिल्वं शिवार्पणम्।
पुत्राय योपते सोमयज्ञा महापुण्यम् एकबिल्वं शिवार्पणम् दंतिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिधं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस् त्रैः कोमलैषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयज्ञा महापुण्यम् सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पा
विष्णु रूपिणे अग्रत शिव रूपाय एक बिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेच्छिव सन्निधौ सर्व पाप विनिर्मुक्ता शिवलोकमवाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पाप संहारं एक बिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस्चित्रैः कोमलैषु वै शिव पूजां करिष्यामि एक बिल्वं शिवार्पणम् अखंड बिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्व पापेभ्यः एक बिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्ना महापुण्यम् एक बिल्वं शिवार्पणम् दन्तिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एक बिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोर पाप संहारं एक बिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय बिल्वाष्टकमिदं पुण्यं यः पठेच्छिव सन्निधौ सर्व पाप विनिर्मुक्ता शिवलोकमवाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पाप संहारं एक बिल्वं शिवार्पणम्।
हश्चित्रैः कोमलेषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्ड पापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्ना महापुण्यम् सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हश्चित्रैः कोमलेषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्ना महापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि
वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षं नमस्यामि स्पर्शनं पापनाशनम् अघोर पाप संहारम् एक बिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एक बिल्वं शिवार्पणम् बिल्वाष्टकमिधं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पाप संहारं एक बिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस् त्रैः कोमलैः शिवपूजां करिष्यामि एक बिल्वं शिवार्पणम् अखण्ड बिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्व पापेभ्यः एक बिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एक बिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोर पाप संहारम् एक बिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय
मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यम् यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। पाप संहारं एकबिल्वं
हश्चित्रैः कोमलेषु वै शिवपूजां करिष्यामि सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिधं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हश्चित्रैः कोमलेषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् वा
वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वम् शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् नमस्यामि स्पर्शनम् पापनाशनम् अघोर पाप संहारम् एक बिल्वम् शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एक बिल्वम् शिवार्पणम् बिल्वाष्टकमिदं पुण्यम् यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पाप संहारं एक बिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस्चित्रैः कोमलेषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यः शिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् एक बिल्वं शिवार्पणम् दन्तिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वम् शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् नमस्यामि एक बिल्वम् शिवार्पणम् दर्शनम् बिल्ववृक्षस्य स्पर्शनम् पापनाशनम् अघोर पाप संहारम् मूलतो ब्रह्मरूपाय मत्
मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। पापसंहारं एकबिल्वं
स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् नमस्यामि एकबिल्वम् शिवार्पणम् दर्शनम् बिल्ववृक्षस्य स्पर्शनम् पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वम् शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् त्रिदलम् त्रिगुणाकारम् त्रिनेत्रं च त्रियायुधम् त्रिजन्मपापसंहारम् एकबिल्वम् शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हस्त त्रैहि कोमलै शुभै शिव पूजां करिष्यामि एकबिल्वम् शिवार्पणम् अखण्ड बिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्वपापेभ्यः एकबिल्वम् शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् वाजपेय शतानि च कोटि कन्या महादानम् एकबिल्वम् शिवार्पणम् पार्वत्या स्वेदतोत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् नमस्यामि एकबिल्वम् शिवार्पणम् दर्शनम् बिल्ववृक्षस्य स्पर्शनम् पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वम् शिवार्पणम्
बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च हस्चित्रैहि कोमलैषु वै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे सर्वपापेभ्यः एकबिल्वं शिवार्पणम्। सालग्रामशिलामेकां जातु विप्राय योपते सोमयघ्न महापुण्यम् सहस्राणि वाजपेय शतानि च कोटि कन्या महादानं एकबिल्वं शिवार्पणम्। पार्वत्या स्वेदतोत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च हस् कोमलैषु वै शिवपूजां करि
पश्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यः योपते सोमयज्ञा महापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपाप संहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् संहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च हश्चित्रैः कोमलैः शिवपूजां करिष्यामि सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकां जातु विप्राय योपते सोमयज्ञा महापुण्यम् वाजपेय शतानि च कोटि कन्या महा
महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् मध्यतो विष्णुरूपिणे अग्रत शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिधं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्।